ॐ नमो भगवते श्रीनृसिंहाय नमः। श्रीनृसिंहपुराणम् अथ प्रथमोऽध्यायः। प्रयाग में ऋषियों का समागम, सूत जी के प्रति भारद्वाज का प्रश्न, सूत जी द्वारा कथारंभ और सृष्टि का वर्णन। श्री लक्ष्मी नृसिंहाय नमः। श्री वेदव्यासाय नमः। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं चैव ततो जयमुदीरयेत्। तप्तहाटककेशान्त ज्वलत्पावकलोचना वज्रधिकनखस्पर्श दिव्यसिंहं नमोऽस्तुते। पान्तुभो नरसिंहस्य नखलाङ्गोकोटयः हिरण्यकशिपोपर्क्ष श्रोत्रास्त्रिकर्दमारुणाः हिमवद्वासिनः सर्वे मुनयो वेदपारगाः। त्रिकालज्ञा महात्मानो नैमिषारण्यवासिनः येर्बुदारण्यनिरता पुष्करारण्यवासिनः महेन्द्रादिरता ये च विन्ध्यनिवासिनः धर्मारण्यरता ये च दण्डकारण्यवासिनः श्रीशैलनिरता ये च कुरुक्षेत्रनिवासिनः कौमारपर्वते ये च पम्पानिवासिनः एते चान्ये च बहवः सशिष्या मुनयो मलाः। माघमासे प्रयागं तो स्नानं तीर्थं समागताः। तत्र स्नात्वा यथा न्यायं कृत्वा कर्म जपादिकं नत्वा तु माधवं देवं कृत्वा च पितृतर्पणं दृष्ट्वा तत्र भरद्वाजं पुण्यतीर्थनिवासिनं तं पूजयित्वा विधिवत् तेनैव च सुपूजिताः। आसनेषु विचित्रेषु वृष्यादिषु यथाक्रमं भरद्वाजेन दत्तेषु आस्ते नास्ते तपोधनाः। कृष्णाश्रिता कथा सर्वे परस्परमथ ब्रुवन् कथान्तेषु ततस्तेषां मुनीनां भवेतात्मनाम्। आजगाम महातेजा तत्र सूतो महामतिः व्यासशिष्यः पुराणज्ञो लोमहर्षणसंज्ञकः तान् प्रणम्य यथा न्यायं स च तैश्चाभिभूषितः उपविष्टो यथा योग्यं भरद्वाजमतेन सह व्यासशिष्यं सुखासीनं ततस्तं लोमहर्षणं स पप्रच्छ भरद्वाजो मुनीनामग्रतस्तदा। भरद्वाज उवाच शौनकस्य महासत्रे वाराहाख्यातु संहिता त्वत्तः श्रुत्वा पुरा सूत एतैरस्माभिरेव च साम्प्रतं नारसिंहाख्यां त्वत्तः पौराणसंहितां श्रोतुमिच्छाम्यहं सूत श्रोतुकामा इमे स्थिताः। अतस्त्वां परिपृच्छामि प्रश्नमेतं महामुने ऋषीणामग्रतः सूत प्रातर्ह्येषां महात्मनां कुत एतत् समुत्पन्नं केन वा परिपाल्यते कस्मिन् वा लयमभ्येते जगदेतच्चराचरम् किं प्रमाणं च वै भूमे नृसिंहं केन तुष्यते कर्मणा तु महाभाग तन्मे ब्रूहि महामते। कथं च सृष्टिरादि स्यात् अवसानं कथं भवेत् कथं युगस्य गणना किं वा स्यात्तु चतुर्युगं को वा विशेषतेष्वस्त्र का वावस्था कलौ युगे कथमाराध्यते देवो नरसिंहोऽप्यमानुषै क्षेत्राणि कानि पुण्यानि के च पुण्याशिलोच्चयाः नद्यश्च कापरा पुण्या नृणां पापहरा शुभाः देवादीनं कथं सृष्टि मनोमन्वन्तरस्य तु तथा विद्याधरादीनां सृष्टिरादौ कथं भवेत् यज्वानः के च राजानः के च सिद्धिं परां गताः एतत् सर्वं महाभाग कथयस्व यथाक्रमम्। सूत उवाच
व्यास प्रसादात् जानामि पुराणानि तपोधनाः तं प्रणम्य प्रवक्ष्यामि पुराणं नारसिंहकम् पाराशर्यं परमपुरुषं विश्वदैनैकयोनिं विद्यावन्तं विपुलमतिदं वेदाङ्गवेद्यं शश्वच्छान्तं शमितविषयं शुद्धतेजो विशालं वेदव्यासं विगतशमलं सर्वदाहं नमामि। नमो भगवते तस्मै व्यासायामिततेजसे यस्य प्रसादात् वक्ष्यामि वासुदेवकथामिमाम्। सुनिर्णीतो महान् प्रश्न त्वया यः परिकीर्तितः विष्णुप्रसादेन विना वक्तुं केनापि शक्यते। तथापि नरसिंहस्य प्रसादादेव तेऽधुना प्रवक्ष्यामि महापुण्यं भारद्वाज शृणुष्व मे। शृण्वन्तु मुनयः सर्वे सशिष्यास्त्वयते स्थिता पुराणं नरसिंहस्य प्रवक्ष्यामि यथा तथा। नारायणादिदं सर्वं समुत्पन्नं चराचरं तेनैव पाल्यते सर्वं नरसिंहादिमूर्तिभिः। तथैव लीलये चान्ते हरो ज्योतिस्वरूपिणी यथैव देव सृजते तथा वक्ष्यामि तच्छृणु। पुराणं हि सर्वेषाम् अयं साधारणः स्मृतः श्लोको यस्तं मुने श्रुत्वा निशेषं त्वत्ततं शृणु। सर्गश्च प्रतिसर्गश्च वंशो मन्वन्तराणि च वंशानुचरितं चैव पुराणं पञ्चलक्षणम्। आदिसर्गोऽनुसर्गश्च वंशो मन्वन्तराणि च वंशानुचरितं चैव वक्ष्याम्यनुसमासतः। आदिसर्गो महस्तावत् कथयिष्यामि वै द्विजाः यस्मादारभ्य देवानां राज्ञं चरितमेव च ज्ञायते सरहस्यं च परमात्मा सनातनः। प्राक्सृष्टे प्रलयादूर्ध्वं नासीत् किञ्चिद्विजोत्तम ब्रह्मसंयमबुद्धेकं ज्योतिः सर्वकारणं नित्यं निरञ्जनं शान्तं निर्गुणं नित्यनिर्मलम् आनन्दसागरं स्वच्छं यं काङ्क्षति मुमुक्षवः। सर्वज्ञं ज्ञानरूपत्वात् अन्तजमव्ययव्ययम् सर्गकाले तु सम्प्राप्ते ज्ञात्वा सो ज्ञात्रिनायकः। अन्तरलीनं विकारं च तत्स्रष्टुमुपचक्रमे तस्मात् प्रधानमुद्भूतं ततश्चापि महानभूत्। सात्विको राजसश्चैव तामसश्च त्रिधा महान् वैकारिकस्तेजसश्च भूतादिश्चैव तामसः। त्रिविधोऽयम् अहङ्कारो महत्त्वादज्जायतः। यथा प्रधानं हि महान् महता स तथा वृतः। भूतादिस्तु विकुर्बाण शब्दतन्मात्रकं ततः। ससर्ज शब्दतन्मात्रा दाकाशं शब्दलक्षणं शब्दमात्रं तथाकाशं भूतादिसमावृणोत्। आकाशस्तु विकुर्बाण स्पर्शमात्रं ससर्जः। बलवान्नभवद्वायो तस्य स्पर्शो गुणो मतः। आकाशं शब्दतन्मात्रं स्पर्शमात्रं तथा वृणोत्। ततो वायुविकुर्बाण रूपमात्रं ससर्जः। ज्योतिरुत्पद्यते वायो तद्रूपगुणमुच्यते। स्पर्शमात्रं तु तैवायो रूपमात्रं समावृणोत्। ज्योतिश्चापि विकुर्बाणं रसमात्रं ससर्जः। सम्भवन्ति ततोऽम्भांसे रसाधाराणि तानि तु। रसमात्राणि चाम्भांसे रूपमात्रं समावृणोत्। विकुर्बाणानि चाम्भांसे गन्धमात्रं ससर्जिरे। तस्माज्जाता महीचेयं सर्वभूतगुणाधिका। सङ्घातो जायते तस्मात् तस्य गन्धगुणो मतः। तस्मिंस्तु तन्मात्रा तेन तन्मात्रता स्मृता। तन्मात्रण्यविशेषाणि विशेषाक्रमशोपराः।
भूततन्मात्रसर्गोऽयम् अहङ्कारात्तु तामसात् कीर्तितस्ते समासेन भरद्वाजा मया तव तेजसानिन्द्रियाण्याहो दैवा वैकारिकादश एकादशं मनश्चात्र कीर्तितं तत्र चिन्तकैः बुद्धीन्द्रियाणि पञ्चात्र पञ्चकर्मेन्द्रियाणि च तानि वक्ष्यामि तेषाञ्च कर्माणि कुलपावन श्रवणे च दृशो जिह्वा नासिका त्वक्च पञ्चमे शब्दादिज्ञानसिद्ध्यर्थं बुद्धियुक्तानि पञ्च वै पायुपस्थे हस्तपादौ वाग्भरद्वाज पञ्चमे विसर्गानन्दशिल्पे च गात्युके कर्म तस्मृतम् आकाशवायुतेजांसे सलिलं पृथिवी तथा शब्दादिभिर्गुणे विप्र संयुक्तान्युत्तरोत्तरे नानावीर्या पृथग्भूता ततस्ते संहतिं विना न शक्नुवन् प्रजां स्रष्टुम् असमागम्य कृत्स्नसः समेतान्योन्यसंयोगम् परस्परसमाश्रयात् एकसङ्घातलक्ष्याश्च सम्प्राप्येकमशेषतः पुरुषाधिष्ठितवाच्च प्रधानानुग्रहेण च महदाद्याभिषेन्तान्त त्वण्डमुत्पादयन्ति ते तत्क्रमेण विवृद्धं तु जलबुद्बुद्वत् स्थितम् भूतेभ्योऽण्डं महाबुद्धे दृहतद्दुदकेशयम् प्राकृतं ब्रह्मरूपस्य विष्णुस्थानमनुत्तमम् तत्राव्यक्तस्वरूपोऽसौ विष्णुर्विश्वेश्वरः प्रभुः ब्रह्मस्वरूपमास्थाय स्वयमेव व्यवस्थितः मेरुरुल्बमभूतस्य जरायुश्च महीधराः गर्भोदकं समुद्राश्च तस्या भुवन्महात्मनः अद्रिद्वीपसमुद्राश्च स ज्योतिर्लोकसङ्ग्रहः तस्मिन्नण्डे भवत्सर्वं स देवासुरमानुषम् रजोगुणयुतो देवा स्वयमेव हरिः परः ब्रह्मरूपं समास्थाय जगत्सृष्टो प्रवर्तते सृष्टं चापात्यनयुगं यावत्कल्पविकल्पना नरसिंहादिरूपेण रुद्ररूपेण संहरेत् ब्रह्मेण रूपेण सृजत्यनन्तो जगत्समस्तं परिपातुमिच्छन् रामादिरूपं स तु गृह्यपाति भूत्वाथ रुद्र प्रकरोति नाशम् इति श्रीनरसिंहपुराणे सर्गनिरूपणो नाम प्रथमोऽध्यायः। अथ द्वितीयोऽध्यायः ब्रह्मा आदि की आयु और काल का स्वरूप। सूत उवाच ब्रह्मा भूत्वा जगत्सृष्टौ नरसिंह प्रवर्तते यथा ते कथयिष्यामि भरद्वाज निबोध मे नारायणाख्यो भगवान् ब्रह्मलोकपितामहः उत्पन्न प्रोच्यते विद्वन् नित्योऽसावपचारतः निजेन तस्य मानेन आयुर्वर्षं 100 स्मृतम् तत्पराख्यं तदर्धं च पराधर्म विधीयते कालस्वरूपं विष्णुश्च यन्मयोक्तं तवानघ तेन तस्य निबोधत्वं परिमाणोपपादनम् अन्येषां चैव भूतानां चराणामचराश्च ये भूभूत्सागरधीनाम शेषाणां च सत्तम संख्याज्ञानं च ते वच्मि मनुष्याणां निबोध मे 18 निमेषास्तु काष्ठे का परिकीर्तिता काष्ठा 30 कला ज्ञेया कला 30 मुहूर्तकम् 30 संख्यैरहोरात्रं मुहूर्तैर्मानुषं स्मृतम् अहोरात्राणि तावन्ते मासपक्षद्वयात्मकः ते षड्भिरयनं मासे द्वयने दक्षिणोत्तरे अयनं दक्षिणं रात्रे देवानामुत्तरं दिनम् अयनद्वितीयं वर्षं मर्त्यानामिह कीर्तितम् नृणां मास पितॄणां तु अहोरात्रमुदाहृतम् वास्वादीनाम् अहोरात्रं मानुषो वत्सर स्मृतः
दिव्यै वर्षसहस्रैस्तु युगं त्रेताद्यसंज्ञितम् चतुर्युगं द्वादशवे तद्विगावं निबोध मे चत्वारि त्रीणि द्वैक्षैकं कृतादिषु यथाक्रमम् दिव्याब्दानां सहस्राणि योगेष्वाहुः पुराविदः तत्प्रमाणे शते सन्ध्या पूर्वात् तत्र विधीयते सन्ध्याशकश्च तत्तुल्यो युगस्यान्तरो हि सः सन्ध्या सन्ध्याञ्चयोर्मध्ये यः कालो वर्तते द्विजा योगाख्यः स तु विज्ञेय कृतत्रेताद्यसंज्ञकः कृतं त्रेता द्वापरश्च कलिश्चेते चतुर्युगम् प्रोच्यते तत्सहस्रं तु ब्रह्मणो दिवसं द्विजा ब्रह्मणो दिवसे ब्रह्मन् मनवस्तो चतुर्दश भवन्ते परिमाणं च तेषां कालकृतं शृणु सप्तर्षयस्तु शक्रौथा मुनस्तत्सु नवोऽपि ये एककालं हि सृजन्ते संह्रियन्ते च पूर्ववत् चतुर्युगानां संख्या च साधिका ह्येकसप्ततिः मन्वन्तरं मनोकाल शक्रादीनामपि द्विजः अष्टौशतसहस्राणि दिव्यया संख्यया स्मृतः द्विपञ्चाशत् तथान्यानि सहस्राण्यधिकानि तु 30 कोट्यास्तु सम्पूर्णा संख्याता संख्यया द्विजा सप्तषष्टिस्तथान्यानि नियुतानि महामुने 20 सहस्राणि कालो यमधिकं विना मन्वन्तरस्य संख्येयं मानुषर्वत्सरर्द्विजा 14 गुणो ह्येषा कालो ब्रह्ममः स्मृतम् विश्वस्यादौ सुमनसा सृष्ट्वा देवांस्तथा पितॄन् गन्धर्वान् राक्षसान् यक्षान् पिशाचान् गुह्यकांस्तथा ऋषीन् विद्याधरांश्चैव मनुष्याहं पशुंस्तथा पक्षिणस्थावरांश्चैव पिपीलकभुजङ्गमान् चातुर्वर्ण्यं तथा सृष्ट्वा नियुज्याध्वरकर्मणि पुनर्दिनान्ते त्रैलोक्यामुपसंहृत्य स प्रभुः शेते चानन्तशयने तावन्तीं रात्रिमव्ययः तस्यान्ते भुवन्महाकल्पो ब्रह्म इत्यभिविश्रुतः यस्मिन् मत्स्यावतारो भून् मथनं च महोदधे त्वद्वाहाः कल्पश्च तृतीय परिकल्पितः यत्र विष्णु स्वयं प्रेत्या वाराहं वपुराश्रितः उद्धर्तुं वसुधां देवीं स्तूयमानो महर्षिभिः सृष्ट्वा जगद्व्योमचार प्रमेय प्रजाश्च सृष्ट्वा सकलास्तथेशः नैमित्तिकाख्ये प्रलये समस्तं संहृत्य शेते हरिरादिदेवः इति श्रीनरसिंहपुराणे सर्गरचनायां द्वितीयोऽध्यायः। अथ तृतीयोऽध्यायः। ब्रह्मा जी द्वारा लोक रचना और 9 प्रकार की सृष्टियों का निरूपण। सूत उवाच तत्र सुप्तस्य देवस्य नाभो पद्मभून्महत् तस्मिन् पद्मे महाभाग वेद वेदाङ्गपारगः ब्रह्मोत्पन्ना सतेनोक्तः प्रजां सृज महामते एवमुक्त्वा तिरोभावं गतो नारायण प्रभुः तथेत्युक्त्वा सतं देवं विष्णुं ब्रह्माथ चिन्तयन् आस्ते किञ्चित् जगद्बीजं नाद्यगच्छत किञ्चन तावत् तस्य महान् रोषो ब्रह्मणो भून्महामनः ततो बालसमुत्पन्ना तस्याङ्के रोषसम्भवः सरुदन्वारितस्तेन ब्रह्मणा व्यक्तमूर्तिना नाम मे देहि चेत्युक्ता तस्य रुद्रेत्यसौ ददौ तेनासो विसृजस्वेते प्रोक्तो लोकमिमं पुनः अशक्तस्तत्र सलिले ममज्जा तपसाष्ट्रता तस्मिन् सलिलमग्रे तु पुनरन्यं प्रजापतिः ब्रह्मा ससर्ज भूतेषु दक्षिणाङ्गुष्टपोपरम् दक्षं वामे ततुङ्गुष्टे तस्य पत्नी व्यजायत स तस्यां जनयामास मनुं स्वायम्भुवं प्रभुः तस्मात् सम्भाविता सृष्टिः प्रजानां ब्रह्मणा तदा
इत्येवं कथिता सृष्टे मया ते मुनिसत्तमा सृजतो जगतिं तस्य किं भूया श्रोतुमिच्छसि भारद्वाज उवाच संक्षेपेण तदाख्यातं त्वया मेलो महर्षण विस्तरेण पुनर्ब्रूहि आदिसर्गं महामते सूत उवाच तथैव कल्पावसाने निशा सुप्तोत्थितः प्रभुः सत्त्वोद्रिक्तस्तदा ब्रह्मा शून्यं लोकमवेक्षतः नारायण परो चिन्त्य पूर्वेषामपि पूर्वजः ब्रह्मस्वरूपे भगवान् आदिसर्वसम्भवः इमं चोदाहरन्त्यत्र श्लोकं नारायणं प्रति ब्रह्मस्वरूपिणं देवं जगत प्रभवात्मकम् आपो नारा इति प्रोक्ता आपो वै नरसूनवः अयनं तस्थिता पूर्वं तेन नारायण स्मृतः सृष्टिं चिन्तयतस्तस्य कल्पादिषु यथा पुरा अबुद्धिपूर्वकं तस्य प्रादुर्भूतं तमस्तदा तमो मोहो महामोह तामिस्रो ह्यन्दसंगितः अविद्या पञ्च पर्वैषां प्रादुर्भूता महात्मनः पञ्चधाधिष्ठितः सर्गो ध्यायतो प्रतिबोधवान् बहिरन्तो प्रकाशश्च संवृतात्मा नगात्मकः मुख्यसर्गः स विज्ञेय सर्गसिद्धिविचक्षणै यत्पुनर्ध्यायस्तस्य ब्रह्मणा समपद्यत तिर्यक् स्रोतस्ततस्तस्मात् तिर्यग्योनिस्ततः स्मृतः पश्वादयस्ते विख्याता उत्पथग्राहिणश्च ये तमप्यसाधकं मत्वा तिर्यग्योनिं चतुर्मुखः ऊर्ध्वस्तोत्रास्तृतीयस्तु सात्विका समवर्ततः तदा तुष्टोऽन्यसर्गं च चिन्तयामास वै प्रभुः ततश्चिन्तयतस्तस्य सर्गं वृद्धिं प्रजापते आर्वास्त्रोतास्तमुत्पन्ना मनुष्या साधका मताः ते च प्रकाशबहुला तमोयुक्ता रजोधिकाः तस्मात् ते दुःखबहुला भूयो भूयश्च कारिणः एते ते कथिता सर्गा बहवो मुनिसत्तमा प्रथमो महता सर्ग तन्मात्राणां द्वितीयकः वैकारिकस्तृतीयस्तु सर्ग इन्द्रियकः स्मृतः मुख्यसर्गश्चतुर्थस्तु मुख्यावस्थावरः स्मृताः तिर्यक् स्रोतश्च यः प्रोक्तः तिर्यग्योनिस्थ उच्यते ततोर्ध्वस्त्रोतसांषष्ठो देवसर्गस्तु सस्मृतः ततोर्वार्को सतां सर्ग सप्तमो मानुषस्मृतः अष्टमोऽनुग्रहः सर्ग सात्विको य उदाहृतः नवमो रुद्रसर्गस्तु नवसर्गा प्रजापतेः पञ्चैते वैकृता सर्गाः प्राकृतास्ते त्रयः स्मृताः प्राकृतो वैकृतश्चैव कौमारो नवमः स्मृतः प्राकृता वैकृताश्चैव जगतो मूलहेतवः सृजतो ब्रह्मण सृष्टे मुत्पन्ना ये मयेरिता तं तं विकारं च परं परेशो मायाधिमधिष्ठाय सुजन्त्यनन्तः अव्यक्तरूपे परमात्मसंज्ञः सम्प्रेर्यमाणो निखिलात्मवेद्यः इति श्रीनरसिंहपुराणे सृष्टिरचना प्रकारणे नाम तृतीयोऽध्यायः। अथ चतुर्थोऽध्यायः। अनुसर्ग के सृष्टा। भारद्वाज उवाच नवधा सृष्टिरुत्पन्ना ब्रह्मणो व्यक्तजन्मनः कथं सा बभृधे सूत एतत् कथय मेऽधुना। सूत उवाच प्रथमं ब्रह्मणा सृष्टा मरीच्यादय एव च मरीचिरत्रिश्च तथा अंगिरा पुलः क्रतुः पुलस्त्यश्च महातेजा प्रचेता भृगुरेव च नारदो दशमश्चैव वसिष्ठश्च महामतिः सनकादयो निवृत्ताख्ये ते च धर्मे नियोजिताः प्रवृत्ताख्ये मरीच्याद्या मुक्त्वैकं नारदं मुनिं
योऽसौ प्रजापतिस्त्वन्यो दक्षिणामाङ्गसम्भवः तस्य दौहित्रवंशेन जगदेतच्चराचरम् देवाश्च दानवाश्चैव सगन्धर्वोरगपक्षिणः सर्वे दक्षस्य कन्यासु जाता परमधार्मिकाः चतुर्विधानि भूतानि यचराणि चराणि च वृद्धिगतानि तान्यैव मनुसर्गोद्भवानि तौ अनुसर्गस्य कर्तारौ मरीच्याद्या महर्षयः वसिष्ठान्ता महाभागा ब्रह्मणो मानसोद्भवा सर्गे तु भूतानि धियश्च खानि ख्यातानि सर्वं सृजते महात्मा स एव पश्चाच्चतुरस्य रूपे मुनिस्वरूपे च सृजन्त्यनन्तः इति श्रीनृसिंहपुराणे चतुर्थोऽध्यायः। अथ पंचमोऽध्यायः। रुद्र आदि सर्गों और अनुसर्गों का वर्णन, दक्ष प्रजापति की कन्याओं की संतति का विस्तार। द्वाज उवाच रुद्र सर्गं तु मे ब्रूहि विस्तरेण महामते पुनः सर्वे मरीच्याद्या ससृजुस्ते कथं पुनः मित्रावरुणपुत्रत्वं वसिष्ठस्य कथं भवेत् ब्रह्मणो मनसा पूर्वं मुत्पन्नस्य महामते। सूत उवाच रुद्रसृष्टिं प्रवक्ष्यामि तत्सर्गाश्चैव सत्तमा प्रतिसर्गं मुनीनां तु विस्तराद्वदतः शृणुः कल्पादावात्मनस्तुल्यं सुतं प्रध्यायतस्ततः प्रादुरासीत् प्रभुरङ्के कुमारो नीललोहितः अर्धनारेर्नरवपो प्रचण्डोतिः शरीरवान् तेजसा भासयन् सर्वा दिशश्च प्रदिशश्च स तं दृष्ट्वा तेजसा दीप्तं प्रत्युवाच प्रजापतिः विभजात्मानमद्य त्वं मम वाक्यान्महामते इत्युक्तो ब्रह्मणा विप्र रुद्रस्तेन प्रतापवान् स्त्रीभावं पुरुषत्वं च पृथक् पृथक् कथाकरोत् बिभेद पुरुषत्वं च दशधा चैकधा च सः तेषां नामानि वक्ष्यामि शृणु मे द्विजसत्तमा अजयकपादहिर्बुद्ध्या कपाली रुद्र एव च हरश्च बहुरूपश्च त्र्यम्बकश्चापराजितः वृषाकपिश्च शम्भुश्च कपर्धीरैव तस्तथा एकादशेते कथिता रुद्रास्त्रिभुवनेश्वराः स्त्रीत्वं चैव तथा रुद्रो बिभेद दशधेकधा उमेव बहुरूपेण पत्नी सैव व्यवस्थिता तपः कृत्वा जले घोरम् उत्तीर्णं स यदा पुरा तदा स सृष्टवान् देवो रुद्रस्तत्र प्रतापवान् तपोबलेन विप्रेन्द्र भूतानि विविधानि च पिशाचान् राक्षसांश्चैव सिंहोष्ट्रम् मकराननान् वेतालप्रमुखान् भूतान् अन्याश्चैव सहस्रशः विनायकानाम् उग्राणाम् 30 कोट्यद्धमेव च अन्यकार्यं समुद्दिश्य सृष्टवान् स्कन्दमेव च एवं प्रकारो रुद्रौसौ मया ते कीर्तितः प्रभुः अनुसर्गं मरीच्यादे कथयामि निबोध मे देवादिस्थावरान्ताश्च प्रजा सृष्टा स्वयंभुवा यदास्य च प्रजा सर्वा न्यववर्धन्त धीमतः तदा मानसपुत्रान् स सदृशानात्मनो सृजत् मरीचिर्मत्रङ्गिरसं पुलस्त्यं पुलहं क्रतुं प्रचेतसं वसिष्ठं च भृगुं चैव महामतिं नवब्रह्माण इत्येते पुराणे निश्चयं गताः अग्निश्च पितरश्चैव ब्रह्मपुत्रौ तु मानसौ सृष्टिकाले महाभागौ ब्रह्मन् स्वायम्भुवोद्गतौ शतरूपां च सृष्ट्वा तौ कन्यां सामनवे ददौ तस्माच्च पुरुषाद्देवे शतरूपा व्यजायत प्रियव्रतोत्तानपादौ प्रसूतिं चैव कन्यकां ददौ प्रसूतिं दक्षाय मनुस्वायम्भुवसुतां
प्रसूत्यां च तदा दक्ष चतुर्विंशतिकं तथा ससर्ज कन्यकास्तासां शृणु नामानि मेधुना श्रद्धा लक्ष्मीर्धृतिस्तुष्टे पुष्टिर्मेधा तथा क्रिया बुद्धिर्लज्जा वपुः शान्तिः सिद्धिः कीर्तिस्त्रयोदशी अपत्यार्थं प्रजग्राह धर्मो दाक्षायणिः प्रभुः श्रद्धादीनां तु पत्नीनां जाता कामादय सुताः धर्मस्य पुत्रपौत्राद्यैर्धर्मवंशो विवर्धितः ताभ्यशिष्ठाय वेयस्त तासां नामानि कीर्तये सम्भूतिश्चानुसूयाश्च स्मृतिः प्रीतिः क्षमा तथा सन्नतिश्चाथ सत्या च ऊर्जाख्यातिर्द्विजोत्तमा तद्वपुत्रो महाभागो मातरिष्वाथ सत्यवान् स्वाहाथ दशमी ज्ञेया स्वधा चैकादशि स्मृता एताश्च दत्ता दक्षेण ऋषीणां भवितात्मनां मरीच्यादीनां तु ये पुत्रा तानहं कथयामि ते पत्नी मरीच्य सम्भूतिर्जज्ञे सा कश्यपं मुनिं स्मृतिश्चाङ्गिरसः पत्नीं प्रसूता कन्यकास्तथा सिने बाले कुहुश्चैव राका चानुमतिस्तथा अनसूया तथा चात्रे जज्ञे पुत्रान् कल्मषान् सोमं दुर्वाससं चैव दत्तात्रेयं च योगिनं योऽसावग्नेरभिमाने ब्रह्मणस्तनयोऽग्रजः तस्मात् स्वाहा सुतान् लेभे त्रीनुदारौ जसोद्विजः पावकं पवमानं च शुचिं चापि जलाशिनं तेषां तु सन्ततवान्ये चत्वारिंशच्च पञ्च च कथ्यन्ते वह्नयश्चैते पिता पुत्रत्रयं च यत् एवमेको न 50 वह्नया परिकीर्तिताः पितरो ब्रह्मणा श्रेष्ठा व्याख्याता ये मया तव तेभ्यः स्वधा सुते जज्ञे मेनां वेधारिणीं तथा प्रजा सृजेतिभ्यादिष्टा पूर्वं दक्ष स्वयंभुवा यथा ससर्ज भूतानि तथा मे शृणु सत्तमा मनसैव हि भूतानि पूर्वं दक्षो सृजन्मुनिः देवान् ऋषींश्च गन्धर्वान् असुरान् पन्नगांस्तथा यदास्य मनसा जाता नाभ्यवर्धन्त ते द्विजा तदा सञ्चित्य स मुनिः सृष्टिहेतो प्रजापतिः मैथुनेनैव धर्मेण शिश्रेक्षुर्विवर्धा प्रजा अशिक्षिन्मुद्वहन् कन्यां वीरणस्य प्रजापते षष्ठीं दक्षो सृजत्कन्या वीरण्यामिति न श्रुतं ददौ सा 10 धर्माय कश्यपाय 13 27 सोमाय चतस्रोरिष्टनेमिने 2 चैव बहुपुत्राय 2 चैवाङ्गिरसे तथा 2 कुशाश्वाय विदुषे तदपत्यानि मे शृणु विश्वे देवास्तु विश्वाय साध्या साध्या न सूयता मरुत्वत्या मरुत्वन्यो वसोस्तु वसवस्मृताः भानोस्तु भानवो देवा मुहूर्ताया मुहूर्तजाः लम्बायाश्चैव घोषाख्यो नागवेथेश्च जामिजा पृथिवे विषयं सर्वम् अरुन्धत्यात्मजायता सङ्कल्पायाश्च सङ्कल्पा पुत्रो जज्ञे महामते ये त्वनेकवसुप्राणा देवा ज्योतिः पुरोगमाः वसवोष्टौ समाख्याता तेषां नामानि मे शृणु आपो ध्रुवश्च सोमश्च धर्मश्चैवानिलो नलः प्रत्यूषश्च प्रभासश्च वसवोष्टौ प्रकीर्तितः तेषां पुत्राश्च पौत्राश्च शतशोथः सहस्रशः साध्याश्च बहवः प्रोक्ता तत्पुत्राश्च सहस्रशः कश्यपस्य तु भार्याया तासां नामानि मे शृणु अदितिर्दितिधनुश्चैव अरिष्टासुरशाखसा सुरभिर्वनिता चैव ताम्रा क्रोधवशा इरा कद्रोर्मुनिश्च धर्मज्ञा तदपत्यानि मे शृणु आदित्यां कश्यपा जाता पुत्रा 12 शोभना तानहं नमतो वक्षे शृणुस्व गदतो मम भर्गो शुश्चार्यमा चैव
मित्रोऽथ वरुणस्तथा सविता चैव धाता च विवस्वंश्च महामते त्वष्टा पूषा तथा चेन्द्रौ द्वादशो विष्णुरुच्यते दित्या पुत्रद्वयं जज्ञे कश्यपादिति न श्रुतम् हिरण्याक्षो महाकायो वराहेण तु यो हतः हिरण्यकशिपुत्रैश्च नरसिंहेन यो हतः अन्ये च बहवो दैत्या धनुपुत्राश्च दानवाः अरिष्टायां तु गन्धर्वा जज्ञिरेत्कश्यपास्तथा सुरासायामथोत्पन्ना विद्याधरगणा बहु गावे स जनयामास सुरभ्यां कश्यपो मुनिः विनतायां तु द्वौ पुत्रौ प्रख्यातो गरुडारुणो गरुडो देवदेवस्य विष्णोरमिततेजसः वाहनत्वं यात्रेत्या अरुणः सूर्यसारथिः ताम्रायां कश्यपाज्जाता षट्पुत्रास्तान् निबोध मे अश्वा उष्ट्रा गर्दभाश्च हस्तिनो गवया मृगाः क्रोधायां जज्ञिरे तद्वत् ये भूम्यां दुष्टजातयः इरावृक्षलतावल्ले क्षणजातिश्च जज्ञिरे खसातो यक्षरक्षांसे मुनिरप्सरसस्तथा कद्रो पुत्रा महानागा दन्दशूका विशुद्बला सप्तविंशतिया प्रोक्ता सोमपत्न्योत सुव्रताः तासां पुत्रा महासत्त्वा बुधाद्यास्तव भन्द्विजा अरिष्टनेमि पत्नीनाम् अपत्यनीह षोडश बहुपुत्रस्य विशुषश्चतस्रो विद्युतः स्मृताः प्रत्यङ्गिरस्तुता श्रेष्ठा ऋषयश्चिकीर्षसत्कृता कृशास्त्वस्य तु देवर्षे देवाश्च ऋषयस्तुताः एते युगसहस्रान्ते जायन्ते पुनरेव हि एते कश्यपदायाता कीर्तितास्थाणुजङ्गमाः स्थितौ स्थितस्य देवस्य नरसिंहस्य धर्मतः एता विभूतयो विप्र मया ते परिकीर्तिताः कथिता दक्षकन्यानां मया ते पत्यसन्ततिः श्रद्धावान् स्मरेदेतां स सुसन्तानवान् भवेत् सर्गानुसर्गो कथितो मया ते समासता सृष्टिविवृद्धिहेतोः पठन्ति ये विष्णुपरा सदा नरा इदं द्विजास्ते विमला भवन्ते इति श्रीनरसिंहपुराणे सृष्टिकथने पञ्चमोऽध्यायः। अथ षष्ठमोऽध्यायः। अगस्त्य तथा वशिष्ठ जी के मित्रावरुण के पुत्र रूप में उत्पन्न होने का प्रसंग। सूत उवाच सृष्टिस्ते कथिता विष्णुर्मयास्य जगतो द्विजः देवदानव यक्षाद्या यक्षोत्पन्या महात्मनः यमुद्दिश्य त्वया पृष्टा पुराहमृषसन्निधौ मित्रावरुणपुत्रत्वं वसिष्ठस्य कथं त्विति तदिदं कथयिष्यामि पुण्याख्यानं पुरातनं शृणुष्वेकाग्रमनसा भरद्वाज विशेषतः सर्वधर्मार्थतत्त्वज्ञ सर्ववेदविदाम्बरः पारगः सर्वविद्यानां दक्षो नाम प्रजापतिः तेन दत्ता शुभा कन्या सर्वा कमललोचना सर्वलक्षणसम्पूर्णा कश्यपाय त्रयोदश तासां नाम वक्ष्यामि निबोधत ममाधुना अदितिर्दितिर्दनो काला मुहूर्ता सिंहिका मुनिः इरा क्रोधा च सुरभि वनिता सुरसाखसा कद्रो शर्मा चैव या तु देवशुनिस्मृता दक्षस्येता तुहितरस्ता प्रदात् कश्यपायसः तासां ज्येष्ठा वरिष्ठा च अदितिर्नामतो द्विजः अदितिर्सुशुभे पुत्रान् द्वादशाग्निः समप्रभान् तेषां नामानि वक्ष्यामि शृणुस्वागततो मम येरिदं वासरं नक्तं वर्तते क्रमशः सदा भर्गो सुस्पर्यमा चैव मित्रोऽथा वरुणस्तथा सविता चैव धाता च विवस्वांश्च महामते त्वष्टा पूषा तथैवेन्द्रो विष्णुर्द्वादशमः स्मृतः एते च द्वादशादित्या तपन्ते वर्षयन्ति च तस्याश्च मध्यमः पुत्रो
वरुणो नाम नामतः लोकपाल इति ख्यातो वारुण्यां दिशि शब्दते पश्चिमस्य समुद्रस्य प्रतीच्यां दिशि राजते जातरोपमय श्रीमान् नास्ते नाम शिलोच्चयः सर्वरत्नमये शृङ्गैर् धातुप्रस्रवणान्विते संयुक्तो भीतिशैलेशो नानारत्नमय शुभः महादरे गुहाभिश्च सिंहशार्दूलनादितः नानाविविक्तभूमेषु सिद्धगन्धर्वसेवितः यस्मिन् गते दिनकरे तमसा पूर्यते जगत् तस्य शृङ्गे महादिव्या जाम्बूनदमये शुभा रम्या मणिमये स्तम्भे विहिता विश्वकर्मणा पुरे विश्वावती नाम समृद्धा भोगसाधने तस्यां वरुण आदित्यो दीप्यमान स्वतेजसा पाते स्वानिमान् लोकान् नियुक्तो ब्रह्मणा स्वयम् उपास्यमानो गन्धर्वै तथैवाप्सरसां गणे दिव्या गन्धानुलिप्ताङ्गौ दिव्याभरणभूषितः कदाचिद् वरुणो यातो मित्रेण सहितो वनम् कुरुक्षेत्रे शुभे रम्ये सदा ब्रह्मर्षि सेविते नानापुष्पफलोपेते नानातीर्थसमाकुले आश्रमा यत्र दृश्यन्ते मुनीनामूर्ध्वरेतसाम् तस्मिंस्तीर्थे समाश्रित्य बहुपुष्पफलोदके चीरकृष्णाजिनधरौ चरन्तौ तप उत्तमम् तत्रैकस्मिन् वनोद्देशे विमलदौर्हदशुभः बहुगुल्मलताकीर्णौ नानापक्षिनिषेवितः नानातरुवनच्छन्नो नलिन्याचोपशोभितः पौण्डरीक इति ख्यातो मीनकच्छपसेवितः ततस्तु मित्रावर्णौ भ्रातरो वनचारिणौ तं तु देशं गतौ देवे विचरन्तौ यदृच्छया ताभ्यां तत्र तदा दृष्ट्वा उर्वशी तु वराप्सरा स्नायन्ते सहितान्याभे सखेभिः सा वरानना गायन्ते च हसन्ते च विश्वास्ता निर्जने वने गौरे कमलगर्भाभा स्निग्धकृष्णशिरोरुहा पद्मपत्रविशालाक्षे रक्तोष्ठे मृदुभाषिणी शङ्खकुन्देन्दुधवले दन्ते विरलै समै शुभ्रो सुनासा सुमुखे सुललाटा मनस्विनी सिंहवत् सूक्ष्ममध्याङ्गे पीनो रुजगनस्तने मधुरालापचतुरा सुमध्यमाचारुहासिनी रक्तोत्पलकरा तन्वे सुपदे विनयान्विता पूर्णचन्द्रनिभा बाला मत्तद्विर्गगामिनी दृष्ट्वा तस्यास्तु तद्रूपं तो देवो विस्मयं गतौ तस्याः हस्तेन लास्येन स्मितेन ललितेन च मृदुना वायुना चैव शीतानिलसुगन्धिना मत्तभ्रमरगीतेन पुंसकोकिलरुतेन च सुस्वरेण हि गीतेन ऊर्वश्या मधुरेण च ऐक्षितो च कटाक्षेण स्कन्दतुस्तावभावपि निमेषापादठो क्रम्य स्वदेहान्मुनिसत्तम वसिष्ठवित्रावरुणात्मजोऽस्ते त्यथोचुरागत्य हि विश्वदेवाः रेतस्त्रिभागं कमले चरत्तत् वसिष्ठ एवं तु पितामहोक्ते त्रिधा समभवेद्रेता कमलेथस्थले जले अरविन्दे वसिष्ठस्थो जाता स मुनिसत्तमः स्थले त्वगस्त्य समभूतो जलमथ्यो महाद्युतिः स तत्र जातो मतिमान् वसिष्ठ कुम्भे त्वगस्त्या सलिलेथ मत्स्यः स्थानत्रये तत्पतितं समानं मित्रस्य यस्मात् वरुणस्य रेतः एतस्मिन्नेव काले तु गता सा उर्वशी दिवम् उपेत्यातान् ऋषीन् देवो गतो भूयस्त्वमाश्रमम् यमावपि तु तप्यते पुनरुग्रं परन्तपः तपसा प्राप्तु कामौ तौ परं ज्योतिः सनातनं तपस्यन्तो सुरश्रेष्ठौ ब्रह्मा गत्येदमब्रवीत् मित्रावरुणको देवो पुत्रवन्तो महाद्युते सिद्धिर्भवति सति यथा युवयोर्वैष्णवे पुनः स्वाधिकारेण स्थीयेतां
अधुना लोकसाक्षिकौ इत्युक्त्वान्तर्दधे ब्रह्मा तौ स्थितौ स्वाधिकारकौ एवं ते कथितं विप्र वसिष्ठस्य महात्मनः मित्रावरुणपुत्रत्वम् अगस्त्यस्य च धीमतः इदं पुंसेयमाख्यानं वारुणं पापनाशनं पुत्रकामास्तु ये केचित् शृण्वन्तीदं शुचिव्रताः अचिरादेव पुत्रांस्ते लभन्ते नात्र संशयः यश्चेतत् पठ्यते नित्यं हव्यकव्ये द्विजोत्तमः देवाश्च पितरस्तस्य तृप्ता यान्ति परं सुखम् यश्चेतत् शृणुयान् नित्यं प्रातरुत्थाय मानवः नन्दते स सुखं भूमौ विष्णुलोकं स गच्छति इत्येतदाख्यानमिदं मयेरितं पुरातनं वेदविदैरुदीरितं पठिष्यते यस्तु शृणोति सर्वदा स याति शुद्धो हरिलोकमञ्जसा इति श्रीनरसिंहपुराणे पुंसवनाख्यानं नाम षष्ठोऽध्यायः। अथ सप्तमोऽध्यायः। मार्कंडेय जी के द्वारा तपस्या पूर्वक श्री हरि की आराधना, मृत्युंजय स्तोत्र का पाठ और मृत्यु पर विजय प्राप्त करना। श्री भरद्वाज उवाच मार्कंडेयेन मुनिना कथं मृत्यो पराजितः एतदाख्याहि मे सूत त्वयेतत् सूचितं पुरा। सूत उवाच इदं तो महदाख्यानं भरद्वाज शृणुष्व मे शृण्वन्तो ऋषयश्चेमे पुरा वृत्तं ब्रवीम्यहम्। कुरुक्षेत्रे महापुण्ये व्यासपीठे वराश्रमे तत्रासीनं मुनिवरं कृष्णद्वैपायनं मुनिं कृतस्नानं कृतजपं मुनिशिष्ये समावृतं वेदार्थतत्त्वज्ञं सर्वशास्त्रविशारदं प्रणिपत्य यथा न्यायं शुकः परमधार्मिकः इममेवार्थमुद्दिश्य तं पप्रच्छ कृताञ्जलिः यमदुष्य वयं पृष्टा त्वयात्र मुनिसन्निधौ नरसिंहस्य भक्तेन कृततीर्थनिवासिना। श्रीशुक उवाच मार्कण्डेयेन मुनिना कथं मृत्युः पराजितः एतदाख्याहि मे तात श्रोतुमिच्छामि तेऽधुना। व्यास उवाच मार्कण्डेयेन मुनिना यथा मृत्युः पराजितः तथा ते कथयिष्यामि शृण्वत्स महामते। शृण्वन्तो मुनयश्चेमे कथ्यमानं मयाधुना मत्स्यस्याश्चैव शृण्वन्तो महदाख्यानमुत्तमम्। भृगोख्यात्यां समुत्पन्नो मृकण्डुर्नाम वै सुतः सुमित्रा नाम वै पत्नीं मृकण्डोस्तु महात्मनः धर्मज्ञा धर्मनिरता पतिशुश्रूषणे रता तस्यां तस्या सुतो जातो मार्कण्डेयो महामतिः भृगुपुत्रो महाभागो बालत्वेऽपि महामतिः बवृधे वल्लभो बाला पित्रा तत्र कृतक्रियः तस्मिन् वै जातमात्रे तु आगमे कश्चिदब्रवीत् वर्षे 12 पूर्णे मृत्युरस्य भविष्यति। श्रुत्वा तन्मात्रे पितरौ दुःखितो तो बभूवतुः विदूयमान हृदय तं निरीक्ष्य महामतेः तथापि तत्पिता तस्य यत्नात् काले क्रियां ततः चकार सर्वा मेधावे उपनीतो गुरुर्गृहो वेदानेवाभ्यसन्न्यस्ते गुरुशुश्रूषणोद्यतः स्वीकृत्य वेदशास्त्राणि स पुनर्गृहमागतः मातृपितॄन् नमस्कृत्य पादयोर्विनयान्वितः तस्थो तत्र गृहे धीमान् मार्कण्डेयो महामुनिः तं निरीक्ष्य महात्मानं सत्प्रज्ञं च विचक्षणं दुःखितो तो वृषं तत्र तन्माता पितरौ शुचा त्रौ दृष्ट्वा दुःखमापन्नो मार्कण्डेयो महामतिः उवाच वचनं तत्र किमर्थं दुःखमीदृशं सदैतत्कुरुषे माता तातेन सह धीमता वक्तुमर्हसि दुःखस्य कारणं मम पृच्छतः इत्युक्ता तेन पुत्रेण
माता तस्या महात्मनः कथयामास तत्सर्वम् आगमे यदुवाचः।